दत्तस्तव स्तोत्र. भूतप्रेतपिशाचाद्या यस्य स्मरणमात्रतः दुरादेव पलायन्ते दत्तात्रेयं नमामि तं. यन्नामस्मरणादैन्यं पापं तापश्च नश्यति. भीतिग्रहार्तिदुःस्वप्नं दत्तात्रेयं नमामि तं. दद्रुस्फोटककुष्ठादि महामारी विषूचिका नश्यन्त्यनेऽपि रोगाश्च दत्तात्रेयं नमामि तं. संगजादेशकालोत्था अपि साङ्क्रमिका गदाः शाम्यन्ति यत्स्मरणो दत्तात्रेयं नमामि तं. सर्पवृश्चिकदष्टानां विषार्तानां शरीरिणां यन्नाम शान्तिदं शीघ्रं दत्तात्रेयं नमामि तं. त्रिविधोत्पातशमनं विविधारिष्टनाशनं यन्नाम क्रूरभीतिघ्नं दत्तात्रेयं नमामि तं. वैर्यादिकृतमन्त्रादि प्रयोगा यस्य कीर्तनात् नश्यन्ति देवबाधाश्च दत्तात्रेयं नमामि तं. यच्छिष्यस्मरणात् सद्यो गतनष्टादिलभ्यते य ईशः सर्वतस्त्राता दत्तात्रेयं नमामि तं. जयलाभयशकामादा तूर्यदत्तस्य यस्तवं भोगमोक्षप्रदस्येमं पठेद्दत्तप्रियो भवेत्. इति श्री श्री वासुदेवानंद सरस्वती विरचितं दत्तस्तव स्तोत्रं संपूर्णम्.